गुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। निषुसीदगणपते गणेषु त्वामाहुर्विप्रतमं कवीनाम्। न ऋते त्वत्क्रियते किञ्चनारे महामर्कं मघवन् चित्रमर्च। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्यवतु। शतधारमुत्समक्षीयमाणं विपश्चितं पितरं वक्त्वानाम्। मेलिं वदन्तं पित्रोरुपस्थेतं रोदसी विवृतं सत्यवाचम्। ऋचो अक्षरे परमे व्योमन्यस्मिन् देवा अधिविश्वे निषेदुः। यस्तन्न वेदकिमृचा करिष्यति ययित्तद्वितुस्तजिमे समासते। ॐ अग्निरे पुरोहितं यज्ञस्य देवमृत्विजम्। होतारं रत्नधातमम्। अग्निः पूर्वेभिर्ऋषिभिरेभ्यो नूतनैरुत स देवान् रक्षति। अग्निना रयिमश्नवत्कोशमेव दिवे दिवे यशसं वीरवत्तमम्। अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स यद्देवेषु गच्छति। अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः। देवो देवेभिरागमत्। यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तत्सत्यमङ्गिरः। उपत्वाग्ने दिवे दिवे दोषावस्तद्धिया वयम्। नमो भरन्तयेमसि। राजन्तमध्वराणां गोपामृतस्य दीदिविम् वर्धमानं स्वेदमे। स नः पितेव सूनवेग्ने सूपायनो भव स च स्वानस्वस्तये। वायवायाहि दर्शते मे सोमा अलङ्कृताः। तेषां पाहि श्रुधीहवम्। वायगुप्तेभिर्जरन्ते त्वामच्छाजरिताराः। सुतसोमा अहर्विदाः। वायो तव प्रपृञ्चति धेनाजिगातिदासुषे। पुरोची सोमपीतये। इन्द्रवायु इमे सुतावुपप्रयोभिरागतम्। इन्दवो वामुशन्तिः। वाजविन्द्रश्च चेतथः सुतानां वाजिनीवसु। तावायातमुपद्रवत्। वाजविन्द्रश्च सुन्वत आयातमुपरिष्कृतम्। मक्ष्वीत्थाधियाररा। मित्रं हुवे भूतदक्षं वरुणं च रिषादसम्। धियं घृताचीं साधन्ता। ऋतेन मित्रावरुणावृतावृधावृतस्पृशा। क्रतुं बृहन्तमासाथे। कवीना मित्रावरुणाद्विजाता पुरुक्षया। दक्षं दधाते अपसमम्। अश्विना यज्वरीरिषो द्रवत्पाणी शुभस्पती। पुरोभुजा जनस्य तम् अश्विना पुरोदंससा नराशवीरया धिया धिष्ण्यावनतं गिराः। दस्रा युवाकवः सुतानासत्या वृक्तबर्हिषः आयातं रुद्रवर्तनी। इन्द्रायाहि चित्रभानो सुराजिवे त्वायवाः अन्वेभिस्तना पूतासाः। इन्द्रायाहि धियेषितो विप्रजूतः सुतावतः उपब्रह्माणि वाघताः। इन्द्रायाहि तूतूजानमुपब्रह्माणि हरिवः सुदेदधिष्मनश्चनाः। सोमासश्चर्षणीधृतो विश्वे देवास आगता दास्वांसो दाशुषः सुतम्। विश्वे देवासो अप्तुरः सुतमागन्ततूर्णयः उस्रादिभस्वसराणि। विश्वे देवासो अश्रिधजेहि मायासो अद्रुहाः मेधं जुषन्तवह्नयः। पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टु धिया वसुः। चोदयित्री सुहृदानां चेतन्ती सुमतीनां यज्ञं दधे सरस्वती। महो अन्नः सरस्वती प्रचेदयति केतुना धियो विश्वा विराजति। सुरूपकृत्रुमूतये सुदुघामिव गोदुहे जुहोमसिद्यविद्यवि। उपनः सवनागहि सोमस्य सोमपाः पिब गोदायिद्रेवतो मदाः। अथा ते अन्तमानां विद्याम सुमतीनां मानो अतिख्य आगहि। परेहि विग्रमस्तृतमिन्द्रं पृच्छा विपश्चितम् यस्ते सखिभ्यावरम्। उदब्रुवन्तु नो निधो निरण्यतश्चिदारत दधानागिन्द्रयिद्दुवाः। उत नः सुभगां हरिर्वोचेयर्दस्म कृष्टजाः स्यामेदिन्द्रस्य शर्मणि। ये वासुमासवे भरयज्ञश्रियं प्रमादनम् पदयन्मन्दयत्सकम्। अस्य पीत्वा सदक्रतो घनो वृत्राणामभवः प्रावो वाजेषु वाजिनम्। तं त्वा वाजेषु वाजिनम् वाजयामः सदक्रतो घनानामिन्द्रसातये। यो रायो ओमनिर्मान् सुबारः सखा तस्मादिन्द्राय गायत। आत्वेतानिषीदतेन्द्रमभिप्रगायत सखायस्तोमवाहसः। पुरोगमं पुरोणामीशानं वार्याणाम् इन्द्रं सोमे सचा सुते। सखा नो योग आभूवत्सराये सपुरन्ध्याम् गमद्वाजेभिरासनाः। यस्य संस्थेन वृण्वते हरी समत्सु सत्रवः तस्मा इन्द्राय गायत। सुतपाव्ने सुताजिमे शुचयो यन्ति वीतये सोमासो दध्याशिरः। त्वं सुतस्य पीतये सद्यो वृद्धो अजायथाः। इन्द्रज्येष्ठ्याय सुक्रतो। ते सन्तु प्रचेतसे। त्वां स्तोमा अविवृधन् त्वामुक्था शतक्रतो त्वां वर्धन्तु नो गिराः। अक्षीतोतिस्तने दिवं वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वानि पौंस्या मानो मर्ता अभिद्रोहन्तनूनामिन्द्रगिर्वणः ईशानो यवयावधम् युञ्जन्ति भ्रद्रमरुषं चरन्तं परितस्थुषाः रोचन्ते रोचनादिवि युञ्जन्त्यस्य काम्या हरिविपक्षसारथे सोनाधृष्णो नृवाहसा केतुं कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः। आदहस्वधामनुपुनर्गर्भत्वमेरिणे दधानानाम यज्ञियम् वीरुचिदारुजग्नभिर्गुहाचिदिन्द्रवह्निभिः अविन्दमुश्रिया अनो देवयन्तो यथा मतिमच्छा विदद्मसुङ्गिराः महामनोषतश्रुतम् इन्द्रेण संहिदृक्षसे सञ्जग्मानो अभिभ्युषा मन्दूसमानवर्चसा अनवद्यैरभिद्योभिर्मखः सहस्वदर्चति गणैरिन्द्रस्य काम्यैः। अतः परिज्मन्नागहि दिवो वा रोचनादधि समस्मिन् वृञ्जते गिराः। मितो वा सातिमीमहे दिवो वा पार्थिवादधि इन्द्रं महो वारजसः। इन्द्रमिद्धासिनो बृहदिन्द्रमर्केभिरक्किनाः इन्द्रं वाणीरनूषत इन्द्रयद्धर्योः स च सम्मिश्रावचोयुजा इन्द्रो वज्रीहिरण्यजाः इन्द्रो दीर्घायचक्षसा सूर्यं रोहयद्गिरि दिगोभिरद्रिमैरयत्। इन्द्रवाजेषु नोपसहस्रप्रधनेषु च उग्रभुग्राभिरोतिभिः इन्द्रं वयं महाधन इन्द्रमर्भे हवामहे युजं वृत्रेषु वज्रिणम् स नो मृगन्नमुं चरुं सत्रादावन्नपावृधि अस्मभ्यमप्रतिष्कुतः। तुञ्जे तुञ्जेयमुत्तरे स्तोमा इन्द्रस्य वज्रिणाः नविन्धे अस्य सुष्टुतिम् वृषा यूथे वंसकः कृष्टीरीयर्त्योजसा ईशानो अप्रतिष्कुतः। एकश्चर्षणीनां वसूनामिरज्यति इन्द्रः पञ्चक्षितीनाम् इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। येन्द्रसानसिं रजिं सजित्वानं सदासहम् परिशिष्टमूतये भर नियेन मुष्टिहत्यया निवृत्तारुणधामहै गोदासोऽन्यर्वता इन्द्रत्वोदा स आभयं वज्रं घनादधीमहि जयेम संयुधिस्पृधाः। वयं सूरेभिरस्तेभिरिन्द्रत्वया युजा वयम् सासह्याम वृतन्यतः। महा इन्द्रः परश्चनुमाहित्वमस्तु वज्रिणे यौर्न प्रथिनाशवाः समूहे वाज आसतनरस्तोकस्य सनीतौ। विप्रासो वाधियायवाः। यः कुक्षिः सोमपातमः समुद्र इव पिन्वते। उर्वीरापो न काकुदाः। एवा ह्यस्य सूनृता विरप्सी गोमती मही। पक्वा शाखा न दाशुषे। एवा हि ते विभूतय भूतय इन्द्रमावते। सद्यश्चित्सन्ति दाशुषे। एवा ह्यस्य काम्यास्तोम उक्थं च शंस्या। इन्द्राय सोमवीतये। इन्द्रे हिमस्यन्धसो विश्वेभिः सोमपर्वभिः। महाभिष्टिरोजसा। एमेनं सृजता सुते मन्दिमिन्द्राय मन्दिने। चक्रिं विश्वानि चक्राये। मत्स्वासुप्रमन्दिभिस्तोमेभिर्विश्वदर्शने। स चैषु सवनेष्वा। असृग्रमिन्द्रते गिरः प्रजित्वामुदहासत। अजोषा वृषभं पतिम्। सञ्चोदय चित्रमर्वाग्राध इन्द्रवरेण्यम्। असदित्ते विभु प्रभु। अस्मान् सुतत्र चोदयेन्द्र राजेरभस्वतः। सुविद्युम्नयशस्वतः। सङ्गोम इन्द्रवाजवदस्मे पृथुस्रवो बृहत्। विश्वायुर्धेह्यक्षीतम्। अस्मे धेहि स्रवो बृहद्युम्नं सहस्रसातमम्। इन्द्रतारथिनीरिषाः। वसोरिन्द्रं वसोपतिं गीर्भिर्गृणन्त ऋग्मियम्। होमगन्तारमूतये। सुते सुतेऽन्योदशे बृहद्बृहतये धरिः। इन्द्राय शोषमर्चति। गायन्ति त्वा गायत्र्योऽर्चन्त्यर्कमर्किणाः। ब्रह्माणस्त्वा सदक्रतवुद्ध्वंसमीव येमिरे। यत्सानोऽस्सानुमारोहद्भूर्यस्पष्टकर्त्वम्। तदिन्द्रो अर्थं चेदति यूथेन वृष्णिरेजति। युक्ष्वा हि केशिना हरिवृषणा कक्ष्यप्रा। अथा न इन्द्र सोमपा गिरामुपसृतिं चर। ये हि स्तोमान् अभिस्वराभिगृणीह्यारूप। ब्रह्म च नो वसो सचेन्द्र यज्ञं च वर्धय। उक्थमिन्द्राय शंस्यं वर्धनं पुर्निष्षिधे। शक्रो यथा सुतेषु नो रारणः सख्येषु च। समित्सखित्वयीमहेतं राजेतं सुवीर्ये। सशक्रपुतनः शकदिन्द्रो वसुदयमानः। सुविवृतं सुनिरजमिन्द्रत्वादातमित्यसाः। गवामपव्रजं वृधिकृष्वराधो अद्रिवः। न हि त्वा रोदसी उभेर्घायमानमिन्वतः। देशः सर्वतीरपः अस्मभ्यं धूनिः। आश्रुत्कर्णश्रुधीहवं नो चिद्दधिष्व मे गिराः। इन्द्रस्तोममिमं मम कृष्वा युजस्थिरन्तरम्। विद्माहि त्वा वृषन्तमं वाजेषु हवनश्रुतम्। वृषन्तमस्य होमः भूतिं सहस्रसातमा। आतून इन्द्रकौशिकमन्दसारस्तुतं पीब। नव्यमायुः प्रसूतिरगृधी सहस्रसामृषिम्। परित्वा निर्वणो गिरा इमा भवन्तु विश्वताः। वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टयः। इन्द्रं विश्वा अवीवृधन्समुद्रव्यचसं गिराः। रथीतमं रथीनां वाजानां सत्पतिं पतिम्। सख्येत इन्द्रवादिनो माभेम शवसस्पते। त्वामभिप्रणोऽनुमोदेतारमपराजितम्। पूर्वीरिन्द्रस्य रातयो न विदस्यन्त्यूतयाः। यदि वाजस्य गोमतस्तोतृभ्यो मंहते मघम्। पुरां भिन्दुर्युवा कविरमीतौजा अजायत। इन्द्रो विश्वस्य कर्मणो धर्ता वज्रीपुरुष्टुतः। त्वं बलस्य गोमतोपावरद्रिवो बिलम्। त्वां देवा अभिभ्युषस्तुज्यमानास आविषुः। तवाहं शूररातिभिः प्रत्यायं सिन्धुमावदन्। उपादिष्टन्त गिर्वणो विजुष्टे तस्य कारवाः। मायाभिरिन्द्रमायिनं त्वं सुष्ठमवातिरः। विजुष्टे तस्य मेधीरास्तेषां सर्वांस्युत्तीरा। इन्द्रमीशा नमोजसाभिस्तोमा अनूषत। सहस्रं यस्य रातय उत वासन्ति भूयसीः। अग्निं दूतं वृणीमहे होतारं विश्ववेदसम्। अस्य यज्ञस्य सुक्रतुम् अग्निमग्निं हवीमभिः सदा हवन्त विस्पतिम्। हव्यवाहं पुरुप्रियम् अग्ने देवा इहावाह जज्ञानो वृक्तबर्हिषे। असि होता नयीव्याः। तां सतो विबोधय यदग्ने यासि दूत्यम्। देवैरासत्सि बर्हिषि घृताहवनदीदिवः प्रतिष्मर्षदोदः। अग्ने त्वं रक्षस्विनाः। अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा। हव्यवाज्जुह्वास्यः कविमग्निमुपस्तुहि सत्यधर्माणमध्वरे। देवमानीवचातनम् यस्त्वामग्ने हविष्पतिर्दूतं देव सपर्यति। तस्य स्म प्रापिता भव। यो अग्निं देववीतये हविष्मान् आविवासति। तस्मै पावकमृळय स नः पावकदीदिवोऽग्ने देवान् इहावह। उपयज्ञं हविश्च नः। स नस्तवानाभरगायत्रेण नवीयसा। रयिं वीरवतीमिषम् अग्ने शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः। इमं स्तोमं जुषस्वनः। सुसमिद्धो न आवह देवान् अग्ने हविष्मते। ओदः पावकयक्षी च मधुमन्तं तनूनपाद्यज्ञं देवेषु नः कवे। अद्या क्रीणिहि वीतये। नराशंसमिह प्रियमस्मिन् यज्ञमुपह्वये। मधुजिह्वं हविष्कृतम् अग्ने सुगतमेरते देवान् आवह। असि होता मनुर्हितः। शृणीतबर्हिरानुषघृतपृष्ठं मनीषिणः। यत्रामृतस्य चक्षणम् विश्रायन्तामृतावृधो द्वारो देवीरसश्चताः। अद्या नूनं च जष्टमे। नक्तोषासा सुपेशसास्मिन् यज्ञमुपह्वये। इदं नो बर्हिरासते। तासु जिह्वा उपह्वये होतारा वीर्या कवी यज्ञं नो यक्षतामिमम्। इळा सरस्वती मही तिस्रो देवीर्मयो भुवः बर्हिः सीदन्त्वस्पृधाः। इह त्वष्टारमग्रियं विश्वरूपमुपह्वये अस्माकमस्तु केवलः। अवसृजा वनस्पते देव देवेभ्यो हविः प्रधातुरस्तु चेतनम्। स्वाहा यज्ञं कृणोतनेन्द्राय विद्वनो गृहे तत्र देवान् उपह्वये। ऐभिरग्ने दुवो गिरो विश्वेभिः सोमपीतये देवेभिर्याहि यक्षी च। आत्मा कण्वा अहूषत गृह्णन्ति विप्रते धियाः देवेभिरग्नागहि। इन्द्रवायुर्बृहस्पतिं मित्राग्निं पूषणं भगम् आदित्यान् मारुतं गणम् प्रवो भ्रियन्त इन्दवो मत्सरामादयिष्णवाः द्रप्सामध्वश्च मूषदाः। ईळते त्वामवस्य वः कण्वासो वृत्तबर्हिषः हविष्मन्तो अलङ्कृताः। घृतपृष्ठा मनोयुजो ये त्वा वहन्ति वह्नयः आदेवान् सोमपीतये। तान्यजत्रामृतामृभोऽग्ने पत्नीवतस्कृधि मध्वः सुजिह्वपायय। ये यजत्राययीभ्यास्ते ते पिबन्तु जिह्वया मधोरग्ने वषट्कृति। आगीं सूर्यस्य रोचनाद्विश्वान् देवान् कोषर्बुधाः विप्रोहो देहवक्षति। विश्वेभिः सोम्यं मध्वग्न इन्द्रेण वायुना पिबा मित्रस्य धामभिः। त्वं होतामनर्हितोऽग्ने यज्ञेषु सीदसि सेमन्नो अध्वरं यज। युक्ष्वाह्यरुषीरथे हरितो देवरोहिताः ताभिर्देवान् इहावह। इन्द्रसोमं पिब ऋतुना त्वा विशन्तिन्दवः मत्सरासस्ततो मृतः। मरुतः पिबत ऋतुना पोत्राद्यज्ञं पुनीतन। यूयं हिष्टासु दानवः अभियज्ञं गृणीहि नोऽग्नावो नेष्टः पिब ऋतुना त्वं हि रत्नधा असि। अग्ने देवा इहावह सादया योनिषु त्रिषु परिभूष पिब ऋतुना। ब्राह्मणादिन्द्रराधसः पिबा सोममृतो वृणो तवेद्धि सख्यमस्तृतम्। युवं दक्षं धृतव्रतमित्रावरुणदूलभम् ऋतुना यज्ञमासाते। द्रविणोदा द्रविणसो ग्रावहस्तासो अध्वरे यज्ञेषु देवमीवते। द्रविणोदा ददातु नो वसूनि यानि शृण्विरे देवेषु तावनामहे। द्रविणोदाः पीपीषति जुहोतः प्रचतिष्ठत नेष्ट्राऋतुभिरिष्यत। यत्त्वा तुरीयमृतभिर्द्रविणोदो यजामहे अधस्मानो दधिर्भव। अश्विना विपदं मधुरीत्यग्नि शुचिव्रता ऋतुना यज्ञवाहसा। गार्हपत्येन सन्त्य ऋतुना यज्ञनीरसि देवान् देवयते यज। आ त्वा वहन्तु हरयो वृषणं सोमपीतये। इन्द्र त्वा शूरचक्षसः। इमा धाना घृतस्नुवो हरी इहोपवक्षतः। इन्द्रं सुखतमे रथे। इन्द्रं प्रातर्हवामह इन्द्रं प्रयत्यध्वरे। इन्द्रं सोमस्य पीतये। उपनः सुतमागहि हरिभिरिन्द्रकेशिभिः। सुते हि त्वा हवामहे। सेवन्नस्तोममागह्युपेदं सवनं सुतम्। गौरो न तृषितः पीब। इमे सोमास इन्दवः सुदासो अधिबर्हिषि। ता इन्द्रसहसे पिब। अयं ते स्तोमो अग्र्यो हृदि स्पृगस्तु सन्तमः। अथा सोमं सुतं पिब। विश्वमित्सवनं सुतमिन्द्रो मदाय गच्छति। वृत्रः सोमपीतये। सेमन्नः काममाप्रेण गोभिरश्वैः शतक्रतो। स्तवामत्वा स्वाध्याः। इन्द्रावरुणयोरहं सम्राजोरवावृणे। आनो मृळात ईदृशे। गन्ताराहि स्तोमसेहवं विप्रस्य मावतः। धर्ताराचर्षणीनाम् अनुकामं तत्त्वयेषामिन्द्रावरुणराय आ। तावाम्येतिष्ठमीमहे। युवाकुहिषयीनां युवाकुसुमतीनां भूयामवाजदाम्नाम् इन्द्रः सहस्रदाम्नां वरुणः संस्यानाम् प्रगर्भवत्युक्थ्याः। तयोरिदवसा वयं सरेमहि च धीमहि। स्यादुत प्ररेचनम्। इन्द्रावरुणवामहं भुवे चित्राय राधसे। अस्मान् सुजिग्युषस्कृतम्। इन्द्रावरुणनूनुवां सिषासन्तीषु धीष्वा। अस्मभ्यं शर्म यच्छतम्। प्रवामस्नोतु दुष्टुतिरिन्द्रावरुणयां भुवे। या वृधासे सदस्तुतिम्। सोमानं स्वरणं गृह्णहि ब्रह्मणस्पते। कक्षीवन्तं यौषिजः। यो देवान् यो अमीवहावसुवित्पुष्टिवर्धनः। सनस्त्रिणक्तुजस्तुरः। मानः संसो अररुषो धूर्तिः प्रणङ्मत्यस्य। रक्षाणो ब्रह्मणस्पते। सखा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः। सोमो हिनोति मर्त्यम्। त्वं तं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यम्। दक्षिणापात्वं ह्रसः। सदसस्पतिमद्भूतं प्रियमिन्द्रस्य काम्यम्। सनिं मेधामयासिषम्। यस्मादृतेन सिद्ध्यति यज्ञो विपश्चितश्चन। स्वधीनां योगमिन्वति। आदृघ्नोति हविष्कृतिं प्राञ्चं वृणोत्यध्वरम्। होत्रा देवेषु गच्छति। नराशंसं सुदृष्टममपश्यं सप्रथस्तमम्। दिवो न सद्ममखसम्। प्रतित्यं चारुमध्वरं गोपीताय प्रहूयसे। मरुद्भिरग्नागहि। न हि देवो न मर्त्यो महस्तवक्रतुं परः। मरुद्भिरग्नागहि। ये महो रजसो विदुर्विश्वे देवासो अद्रुहाः। मरुद्भिरग्नागहि। उग्रा अर्कमानृचुरणाधृष्टा समोजसा। मरुद्भिरग्न आ गहि। ये शुभ्रा घोरवर्पसः सुक्षत्रासो रिशादसः मरुद्भिरग्न आ गहि। येनाकस्याधिरोचने दिवि देवास आसते मरुद्भिरग्न आ गहि। ययीं क्रयन्ति पर्वतान् तिरः समुद्रमर्णवम् मरुद्भिरग्न आ गहि। आये तन्वन्ति रश्मिभिस्तिरः समुद्रमोजसा मरुद्भिरग्न आ गहि। अभित्वा पूर्वपीतये सृजामि सोम्यं मधु मरुद्भिरग्न आ गहि। भद्रं नो अपि वातयमनाः। अयं देवाय जन्मने स्तोमो विप्रेभिरासया अकारिरत्नधातमः। यदिन्द्राय वचो युजा तदक्षर्मनसा हरी समीभिर्यज्ञमासद। तक्षन्नासत्याभ्यां परिज्ञानं सुखं रथम् तक्षं धेनुं सबर्दुघाम्। युवाना पितरा पुनः सत्यमन्त्रादिजूयवाः विभवो विष्ट्यक्रत सम्भो मदासो अग्मतेन्द्रेण च मरुत्वता आदित्येभिश्च राजभिः। उदत्यं च मसन्नभं तुष्टुर्देवस्य निष्कृतम् अकर्त चतुरः पुनः। तेनो रत्नानि धत्तन त्रिरासाप्तानि संवते एकमेकं सुषष्टिभिः। अधारयन्तमह्नयो भजन्त सुकृत्यया भागं देवेषु यज्ञियम्। इहेन्द्राग्नी उपह्वजेतयोरिस्तोममुष्मसि ता सोमं सोमपातमा ता यज्ञेषु प्रशंसतेन्द्राग्नी शुम्भता नरः ता गायत्रेषु गायत ता मित्रस्य प्रशस्तय इन्द्राग्नी ताहवामहे। सोमपा सोमपीतये उग्रासन्ता हवामह उपेदं समनं सुतम् इन्द्राग्नीयेह गच्छताम्। ता महान्तासधस्पती इन्द्राग्नी रक्ष उब्जतम् अप्रजास्तं पत्रिणाः। तेन सत्येन जागृतमधिप्रचेतुने पदे इन्द्राग्नी शर्म यच्छतम्। भ्रातर्युजा विबोधयाश्विनावेह गच्छताम्। अस्य सोमस्य पीतये या सुरथा रथितमोभा देवादिविस्पृशा अश्विनाताह वामहे। या वाङ्कशा मधुमत्यश्विना सूनृतावती तया यज्ञं मिमिक्षतम्। न हि वामस्ति दूरके यत्रा रथेन गच्छतः अश्विना सोमिनो गृहम्। हिरण्यपाणिभूतये सवितारमुपह्वये सनेता देवता पदम्। अपान्नपातमवसे सवितारमुपस्तुहि तस्य व्रतान्युष्मसि। विभक्तारं हवामहे वसोश्चित्रस्य राधसः सवितारं नृचक्षसम्। सखाय आनिषीदत सविता स्तोम्योऽरुणाः दाता राधांसि शुम्भति। अग्ने पत्नीरिहा वह देवानामुशतीरुप त्वष्टारं सोमदीतये। आग्ना अग्न इहावसे होत्रां यविष्ठभारतीं वरोत्रीं धिषणां वह अभिनो देवीरवसा वहः शर्मणा नृपत्नीः अच्छिन्नवत्रासजन्ताम् येन्द्राणीमुपह्वये वरुणानीं स्वस्तये अग्नायीं सोमपीतये। महीद्यौः पृथिवी च न इमं यज्ञं मिमिक्षताम् विवृतान्नो भरीमभिः तयोरिद्धृतवत्त्वयो विप्रारिहन्ति धीतिभिः गन्धर्वस्य ध्रुवे पदे यो न पृथिवी भवानृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः। अतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पां सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदम्। तीव्राः सोमासागह्याशीर्वन्तः सुता इमे वायोतान् प्रस्थितान् विव उभा देवादिविस्पृशेन्द्रवायुः वामहे अस्य सोमस्य पीतये। इन्द्रवायुमनोजुवा विप्राहवन्तभूतये सहस्राक्षाधियस्पती मित्रं वयं हवामहे वरुणं सोमपीतये। यज्ञानाभूतदक्षसा ऋतेन जावृता वृथा ऋतस्य ज्योतिषस्पती ता मित्रावरुणाहुवे वरुणः प्राविता भुवन् मित्रो विश्वाभिरूतिभिः करतान्नः सुराधसः मरुत्मन्तं हवामह इन्द्रमा सोमपीतये सयोर्गणेन तृम्पतु। इन्द्रज्येष्ठामरुद्गणा देवासः पूषराजयः विश्वे मम श्रुताहवम् हतवृत्रं सुदानव इन्द्रेण सहसा युजा मानो दुःशंस ईशत। विश्वान् देवान् हवामहे मरुतः सोमपीतये उग्राहि वृष्णीमातरः जयतामिव तन्यतुर्मरुतामेति धृष्णुया यच्छुभं यातना नरः हस्काराद्विद्युतस्पर्यतो जाता आवन्तु नः मरुतो मृडयन्तु नः। आपोषं चित्रपरिहितमाघ्रीणे धरुणं दिवः आजानष्टं यथा पशुम् पूषा राजानमाघ्रीणिरपगूढं गुहाहिलम् अविन्दच्चित्रपरिहितम् उतो समह्यमिन्दुभिष्टद्युक्तानुशेषीधते गोभिर्यवन्न चर्कृषत्। ओ।